नमस्ते। अद्य कञ्चन नूतनविषयं पठामः। प्रत्येकम् अथवा प्रत्येकस्य अनयोः मध्ये कः प्रयोगः योग्यः इति विषये अद्य चिन्तनं करणीयमस्ति। प्रत्येकम् इति शब्दविषये यदि वयं चिन्तयामः तर्हि सः अव्ययीभावसमासः। अव्ययीभावसमासेन घटितम् इदं रूपमस्ति। एतस्य बहुभिः एवं प्रयोगः क्रियते। उदाहरणार्थम् अहं प्रत्येकस्य छात्रस्य कृते पुस्तकं ददामि इति। किमेतत् योग्यम् इति चेत् न। प्रत्येकस्य इति प्रयोगः अयोग्यः। किमर्थम् इति जानीमः। एतदर्थम् अस्माभिः समासप्रक्रिया ज्ञातव्या। एकम् एकं प्रति इति अर्थे प्रत्येकम् इति प्रयोगः भवति। अतः एकम् एकं प्रति इति लौकिकविग्रहः यः सर्वैः ज्ञायते। एक अधिकम् अम् तथा च प्रति इति अलौकिकविग्रहः। एषः विग्रहः वैयाकरणैः ज्ञायते। तदनन्तरं प्रथमानिर्दिष्टं समास उपसर्जनम् इति पाणिनीयसूत्रेण प्रति इत्यस्य उपसर्जनसंज्ञा। यतोहि अव्ययं विभक्ति समीप समृद्धि इत्यादि यद् दीर्घं सूत्रमस्ति अव्ययीभाव समाससंज्ञाविधायकम् अव्ययीभावसमासविधायकं यत् सूत्रमस्ति तत्र अव्ययम् इति प्रथमान्तं पदम्। अतः तेन पदेन प्रति इति अव्ययं यदुच्यते तस्य उपसर्जनसंज्ञा। तदनन्तरम् उपसर्जनं पूर्वम् इति अनेन पाणिनीयसूत्रेण तस्य पूर्वनिपातः भवति। तदा प्रति एक अम् इति जातम्। अधुना एतस्य कृत्तद्धितसमासाश्च इति सूत्रेण प्रातिपदिकसंज्ञा अस्ति इति कारणतः सुपो धातुप्रातिपदिकयोः इति सूत्रेण अम् इति प्रत्ययस्य लुक् भवति। तदा प्रति एक इति जातम्। अत्र यण्सन्धिकार्ये प्रत्येक इति अभवत्। अधुना कृत्तद्धितसमासश्च इति सूत्रेण प्रातिपदिकसंज्ञा अस्ति इति कारणतः ज्ञाप् प्रातिपदिकात् इति सूत्रतः अनन्तरं स्वौजसमौट् इत्यादि दीर्घसूत्रेण सुबुत्पत्तौ अग्रे किं भवति इति चेत् प्रत्येक सु इति दशायाम् एकं सूत्रम् अत्र विशिष्टं सूत्रम् आगच्छति नाव्ययीभावादतोऽन्त्वपञ्चम्याः इति। अनेन सूत्रेण किं क्रियते इति चेत् यदि अदन्तः अव्ययीभावः अस्ति उदाहरणार्थं प्रत्येक इति अदन्तः अकारान्तः अव्ययीभावः तस्मात् अग्रे यः सुप्रत्ययः अस्ति सु इति उदाहरणार्थं तस्य स्थाने अम् इति आदेशः भवति। केवलं पञ्चमी विभक्तौ तु न भवति। प्रत्येक इति अदन्तः अव्ययीभावः अतः तस्मात् उत्पन्नस्य सुप्रत्ययस्य स्थाने अम् इति आदेशः। प्रत्येक अम् इति अस्ति। अधुना अत्र अकस्सवर्णे दीर्घः इति सवर्णदीर्घः न भवति। अपि च अमिपूर्वः इति सूत्रेण पूर्वरूपं भवति तदा प्रत्येकम् इति जातम्। अधुना एतत् प्रथमाविभक्ति एकवचने रूपमस्ति। अन्यासु विभक्तिषु कथं रूपाणि भवन्ति इति चेत् इतोपि एकं सूत्रम् अत्र आगच्छति। अग्रिममेव सूत्रमस्ति नाम नाव्ययीभावादतोऽन्त्वपञ्चम्याः तदनन्तरं तृतीयासप्तम्योर्बहुलम् इति। तृतीयासप्तम्योर्बहुलम् इति सूत्रं किं वदति? तृतीया तथा च सप्तमी एतयोः विभक्त्योः अम्भावः विकल्पेन भवति। नाम यः प्रत्ययः तत्र उत्पन्नः नाम तृतीया विभक्तिः यदि अस्ति तर्हि टाभ्यां भिस् इति प्रत्ययाः भवन्ति। सप्तमी विभक्तिः यदि अस्ति तर्हि नि ओस्सु इति प्रत्ययाः भवन्ति। एतेषां स्थाने विकल्पेन अम्भावः। यदा अम्भावः न भवति तदा तु यथावत् रूपाणि नाम यथा रामशब्दात् सुप्रत्ययाः यदि भवन्ति तर्हि कथं रूपाणि भविष्यन्ति?
रामेण रामाभ्यां रामैः तद्वत् तृतीया विभक्तौ तथा च सप्तमी विभक्तौ भविष्यन्ति। अतः तृतीया विभक्तौ प्रत्येकेन तथा च प्रत्येकम् इति रूपद्वयम्, सप्तमी विभक्तौ प्रत्येकस्मिन् प्रत्येकम् इति रूपद्वयम्। अधुना सर्वासु विभक्तिषु कथं रूपाणि इति ज्ञातव्यम्। प्रथमा विभक्तौ प्रत्येकं प्रत्येकं प्रत्येकं, द्वितीया विभक्तौ अपि नित्यम् अम्भावः नाव्ययीभावादतोऽन्त्वपञ्चम्याः, अतः प्रत्येकं प्रत्येकं प्रत्येकम्। तृतीया सप्तम्योर्बहुलमिति सूत्रेण प्रत्येकेन प्रत्येकं प्रत्येकाभ्यां प्रत्येकं प्रत्येकैः प्रत्येकम् इति विकल्पघटितानि रूपाणि। चतुर्थी विभक्तौ तावत् प्रत्येकं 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 नाव्ययीभावादतोऽन्त्वपञ्चम्याः अपञ्चम्याः इति उक्तम् इति कारणतः पञ्चमीं विना सर्वत्र अमादेशः भवति। अतः पञ्चमी विभक्तौ तु प्रत्येकस्मात् प्रत्येकाभ्यां प्रत्येकेभ्यः इति रूपाणि। तदनन्तरं षष्ठी विभक्तौ नाम अत्रैव अस्माकं प्रश्नः आसीत् प्रत्येकस्य इति भवति वा इति चेत् न। षष्ठी विभक्तौ एकवचने प्रत्येकं, द्विवचने अपि प्रत्येकं, बहुवचने अपि प्रत्येकं। सप्तमी विभक्तौ पुनः तृतीया सप्तम्योर्बहुलम् इति विकल्पेन अम्भावः प्रत्येकस्मिन् प्रत्येकं प्रत्येकयोः प्रत्येकं प्रत्येकेषु प्रत्येकम् इति एवं रूपेण प्रत्येकशब्दस्य रूपाणि भवन्ति। तस्मात् यः अस्माकं प्रश्नः आसीत् प्रत्येकस्य इति रूपं साधु वा इति चेत् न, अस्माभिः वाक्ये एवं प्रयोगः करणीयः। शिक्षकः प्रत्येकं छात्रस्य कृते पाठं दत्तवान् एवं प्रकारेण। धन्यवादः।